मृगशिराय स्वाहा। घृणानाय स्वाहा। व्यातक्षाय स्वाहा। भुवनेश्वराय स्वाहा। व्यामचरणभोजाय स्वाहा। कापिन्यै स्वाहा। शोषदुष्टाय स्वाहा। कोटरै स्वाहा। स्थलनाशिकाय स्वाहा। विभुत्प्रभाय स्वाहा। बालकशाय स्वाहा। मार्जाय स्वाहा। कटभूतनाय स्वाहा। अष्टाय स्वाहा। कौमार्यै स्वाहा। मृगच्छाय स्वाहा। मृगलोचनाय स्वाहा। जलछिड़की ओम यथावाणं प्रहाणानां कवचबारकभ्यवेत् उद्योगघातानां शान्तिरस्तु कल्याणविद्धिरस्तु। अथ शिक्षातु वास्तुमंडल देवताः ध्यानं। शान्ताकारं, सब लोग हाथ जोड़िए। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगविरधानगम्यं वन्दे विष्णु भवभयहरणं सर्वलोकैकनाथम्। ॐ विष्णवे स्वाहा। ॐ ब्राह्मणे स्वाहा, कर्मणे स्वाहा, विश्वते स्वाहा, मित्राय स्वाहा, पृथ्वीधराय स्वाहा, सावित्र्यै स्वाहा, विजयाय स्वाहा, विभुताय स्वाहा, जयाय स्वाहा, राजलक्ष्म्यै स्वाहा, रुद्राय स्वाहा, मृदो स्वाहा, वत्साय स्वाहा, सुखिने स्वाहा, पर्जन्याय स्वाहा, जयन्ताय स्वाहा, कुलिसाय स्वाहा, सूर्याय स्वाहा, सत्याय स्वाहा, प्रिंसाय स्वाहा, आकाशाय स्वाहा, वायवे स्वाहा, उष्णवे स्वाहा, विजताय स्वाहा, बृहत्तक्षाय स्वाहा, यमाय स्वाहा, गंधर्वाय स्वाहा, भृंगराजाय स्वाहा, मृगयाय स्वाहा, प्रत्यभ्यो स्वाहा, दैर्वाय स्वाहा, सुग्रीवाय स्वाहा, विश्वदन्ताय स्वाहा, वरुणाय स्वाहा, असुराय स्वाहा, शोषाय स्वाहा, पापाय स्वाहा, रोगाय स्वाहा, अहवे स्वाहा, मुख्याय स्वाहा, भल्लाटाय स्वाहा, सोमाय स्वाहा, सर्पाय स्वाहा, आदित्यै स्वाहा, वित्यै स्वाहा, कर्कै स्वाहा, विकटाय स्वाहा, पूतनाय स्वाहा, पापरक्षाय स्वाहा। ॐ स्कन्दाय स्वाहा, कर्मणे स्वाहा, अंबिकाय स्वाहा, वीलिक्षाय स्वाहा, स्कन्दाय स्वाहा, अग्नि स्वाहा, यमाय स्वाहा, नैऋत्यै स्वाहा, वरुणाय स्वाहा, वायवे स्वाहा, कुबेराय स्वाहा, ईशानाय स्वाहा, ब्राह्मणे स्वाहा, अनंताय स्वाहा। ओम यथावाण प्रहाणानां कवितबार भवे। सबको पर जल छिड़किए। ओम यथावाण प्रहाणानां कवितबार भवे तद्देहो घातानां शान्तरष्ट पुष्टरष्ट पुष्टिरस्तु कल्याण विद्धिरस्तु। अथ क्षेत्रपाल मंडल देवताः ध्यानो। यं यं यक्षरूपं दश दिशि वदनं भूमिकं पायमानं संसंसंगारमूर्तिं शिरमुकुटजुटा शेखरं चन्द्रबिम्बं धं धं दित्तिकाया ददधिखा चोद्रहेतं कपालं पं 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 पापनाशं प्रस्वसदिं क्षेत्रपालं नमामि। ॐ क्षेत्रपाल मंडल देवताः स्वाहा। हवन सामग्री बहुत थोड़ा थोड़ा करिएगा, बहुत थोड़ा थोड़ा हवन सामग्री करिएगा। क्या चीज़? खोदना नहीं चाहिए, खोदना नहीं चाहिए। चलिए, क्षेत्रपाल मंडल देवता के नाम से ध्यान करेंगे। ओम क्षेत्रपालाय स्वाहा। ओम अजराय स्वाहा। व्यापकाय स्वाहा। इंद्रचौर्य स्वाहा। इंद्रमूर्ते स्वाहा। वृक्षाय स्वाहा। कुष्तंडाय स्वाहा। वरुणाय स्वाहा। बगुटाय स्वाहा। विमुक्ताय स्वाहा। ओम लिप्ताय स्वाहा। निर्वाय स्वाहा। एकदृष्टाय स्वाहा। ऐरावताय स्वाहा। औषधन्याय स्वाहा। बंधवाय स्वाहा। ओम दुकाय स्वाहा। कंबलाय स्वाहा। भीषणाय स्वाहा। गवाय स्वाहा। घंटाय स्वाहा। व्यालाय स्वाहा। कर्मणे स्वाहा। चन्द्रवरुणे स्वाहा। घटाटोपाय स्वाहा। घटालाय स्वाहा। प्रेतवे स्वाहा। घण्टेश्वराय स्वाहा। विकटाय स्वाहा। मणिमाणाय स्वाहा। गणबन्धवे स्वाहा। डमराय स्वाहा। खण्डिताय स्वाहा। विस्तर्वीराय स्वाहा। मन्तुराय स्वाहा। धनदाय स्वाहा। नागकर्णाय स्वाहा। महाबलाय स्वाहा। हेकर्याय स्वाहा। चीकराय स्वाहा। सिंहाय स्वाहा। मृगयाय स्वाहा। इच्छाय स्वाहा। मृगवाहमेहवाहनाय स्वाहा। दुष्टदुष्टाय स्वाहा। अनलाय स्वाहा। सुकृतुण्डाय स्वाहा। सुधालापाय स्वाहा। दर्वाकाय स्वाहा। पावनाय स्वाहा। पावनाय स्वाहा। जल छिड़के। ॐ यथावाण प्राणानां कवचुब्बारकं भवे तद्देवे मुखातानां शान्तिरस्तु पुष्टिरस्तु वृद्धिरस्तु कल्याणविद्धिरस्तु। यजमानस्य सावधानः प्रधानप्रेष्ठस्य सर्वतो भद्रमण्डलदेवताः ध्यानो। ॐ कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्री प्रधान पीठ। ॐ सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। ॐ विष्णुवे स्वाहा। सोमाय स्वाहा। सभी लोग स्वाहा बोलेंगे तेज आवाज में। ओम सोमाय स्वाहा। ईशानाय स्वाहा। इंद्राय स्वाहा। अग्ने स्वाहा। यमाय स्वाहा। नैऋत्यै स्वाहा। वरुणाय स्वाहा। वायवे स्वाहा। अष्टवसुभ्यो स्वाहा। एकादशरुद्रेभ्यो स्वाहा। द्वादशरुद्रेभ्यो स्वाहा। असनेभ्यो स्वाहा। सपितृभ्यो स्वाहा। सप्तेभ्यो स्वाहा। भूतनागेभ्यो स्वाहा। गंधर्वयो स्वाहा। स्कंदाय स्वाहा। नंदीश्वराय स्वाहा। शूलमहाकालाय स्वाहा। दशगणेभ्यो स्वाहा। दुर्गायै स्वाहा। विष्णवे स्वाहा। स्वाहा सप्रदिभ्यो स्वाहा। मृतरोगाभ्यो स्वाहा। मंगलपतये स्वाहा। अधभ्यो स्वाहा। मृतभ्यो स्वाहा। पृथ्वीधराय स्वाहा। गंगानदीभ्यो स्वाहा। सप्तसागरेभ्यो स्वाहा। मेरेभ्यो स्वाहा। गदाय स्वाहा। त्रिशूलाय स्वाहा। लज्जायै स्वाहा। शक्तये स्वाहा। दण्डमणे स्वाहा। खड्गाय स्वाहा। पाशाय स्वाहा। अंकुशाय स्वाहा। गौतमाय स्वाहा। भरद्वाजाय स्वाहा। विश्वामित्राय स्वाहा। कश्यपाय स्वाहा। जिन्दगुणे स्वाहा। वसिष्ठाय स्वाहा। आन्त्रे स्वाहा। पाराशराय स्वाहा। अरुन्धत्यै स्वाहा। इंद्राय स्वाहा। कौमार्यै स्वाहा। ब्रह्मणे स्वाहा। वाराहै स्वाहा। चामुण्डायै स्वाहा। कृष्णभ्यै स्वाहा। महेश्वराय स्वाहा। वैनिक्याय स्वाहा। जल छिड़कना है। ओम यथावाण प्रहाणानाम ओम यथावाण प्रहाणानां कप्तुर्बारकं भवेत् तद्देवोपघातानां शान्तिरस्तु पुष्टिरस्तु सिद्धिरस्तु कल्याण विद्धिरस्तु। ओम थोड़ा थोड़ा डालेंगे। चलिए भगवान नारायण का ध्यान करेंगे। हरि ओम तुक्ता सदस्तजसरे सदराजलक्ष्मी धर्मिष्ठयारवचसाय गदाधरण्यं मायामृगं दयते सुतमन्नधावद्वन्दे महापुरुषते शरणारविन्दं नीलाम्बुजश्यामलकोमलाङ्गं सीता समारोहृतभानुभागं पाणौ महासायकचारुचापं नमामि रामं रघुवंशनाथम्। ॐ विष्णवे स्वाहा। ॐ विश्वसेनाय स्वाहा। ॐ सुश्रुताय स्वाहा। ॐ गजाननाय स्वाहा। जयसेनाय स्वाहा। हरिमुख्याय स्वाहा। ॐ कालहृदये स्वाहा। ॐ बलाय स्वाहा। प्रबलाय स्वाहा। हिनाक्याय स्वाहा। विश्वेश्वराय स्वाहा। वरुणाय स्वाहा। रुद्राय स्वाहा। सुदर्शन चक्रधाराय स्वाहा। वासुदेवाय स्वाहा। संकर्षणाय स्वाहा। प्रद्युम्नाय स्वाहा। अनिरुद्धाय स्वाहा। केशवाय स्वाहा। नारायणाय स्वाहा। माधवाय स्वाहा। गोविंदाय स्वाहा। विष्णवे स्वाहा। मधुसूदनाय स्वाहा। त्रिविक्रमाय स्वाहा। वामनाय स्वाहा। श्रीधराय स्वाहा। ऋषिकेशाय स्वाहा। पद्मनाभाय स्वाहा। दामोदराय स्वाहा। वास्तुनाथाय स्वाहा। क्षेत्रनाथाय स्वाहा। ब्रजनाथाय स्वाहा। हरिसाय स्वाहा। लक्ष्मी स्वाहा। सुपर्णाय स्वाहा। क्षेत्रनाथाय स्वाहा। धर्माध्यक्षाय स्वाहा। वास्तुनाथाय स्वाहा। इंसाय स्वाहा। तृतीयै स्वाहा। चक्राय स्वाहा। ॐ सत्याय स्वाहा। सत्यनाथाय स्वाहा। सुधानंदाय स्वाहा। आर्यै स्वाहा। कौमातर्यै स्वाहा। कुमुदाय स्वाहा। कुमुदक्षाय स्वाहा। संभवाय स्वाहा। प्रभवाय स्वाहा। चंडाय स्वाहा। प्रचंडाय स्वाहा। पुंडरीकाक्षाय स्वाहा। वामनाय स्वाहा। पूर्णाय स्वाहा। पुष्कराक्षाय स्वाहा। भद्राय स्वाहा। सुभद्राय स्वाहा। संकृष्णाय स्वाहा। सर्पनेत्रे स्वाहा। आनंदाय स्वाहा। नंदाय स्वाहा। जयाय स्वाहा। विजयाय स्वाहा। सुमुखाय स्वाहा। सप्रतिष्ठाय स्वाहा। वीरसेनाय स्वाहा। सुरेश्वाय स्वाहा। धात्रे स्वाहा। विधात्रे स्वाहा। इंद्राय स्वाहा। अग्ने स्वाहा। यमाय स्वाहा। नैऋत्यै स्वाहा। वरुणाय स्वाहा। वायवे स्वाहा। खीरपुड़ी मंगा लो, खीरपुड़ी। ओम वायवे स्वाहा। ईशानाय स्वाहा। अनंताय स्वाहा। ब्राह्मणे स्वाहा। विश्वसेनाय स्वाहा। किससे मांगोगे, सब तो यही है, किसी से कहो। चक्रधराय स्वाहा। माधन्ये स्वाहा। ॐ ब्रह्मणे स्वाहा। ओंकाराय स्वाहा। श्रियै स्वाहा। तुष्टै स्वाहा। सरस्वत्यै स्वाहा। कांताय स्वाहा। महालक्ष्मी स्वाहा। सौभाग्यलक्ष्मी स्वाहा। अमृतलक्ष्मी स्वाहा। कामलक्ष्मी स्वाहा। सत्यलक्ष्मी स्वाहा। भोगलक्ष्मी स्वाहा। योगलक्ष्मी स्वाहा। विद्यालक्ष्मी स्वाहा। श्रीवत्साय श्रीनिवासाय स्वाहा। श्रीकौस्तुभाय रत्नप्रियाय स्वाहा। ॐ किरीटनाय मुकुरकुण्डलपतये स्वाहा। ॐ रज्यवनमालाय स्वाहा। सुदर्शनाथेतिराजाय स्वाहा। पाञ्चजन्याय शङ्खाधिपतये स्वाहा। कौमान्द्रते स्वाहा। गदाधिपतये स्वाहा। सखाङ्गरचापीडे स्वाहा। विष्णवे स्वाहा। ब्राह्मणे स्वाहा। त्र्यम्बकाय स्वाहा। केशवाय स्वाहा। प्राणप्रतिष्ठाय स्वाहा। अनंताय स्वाहा। इंद्राय स्वाहा। ॐ यमाय स्वाहा। नैऋत्यै स्वाहा। वायवे स्वाहा। सोमाय स्वाहा। ईशानाय स्वाहा। नरसिंहाय स्वाहा। चंडाय स्वाहा। प्रचंडाय स्वाहा। भद्राय स्वाहा। सुभद्राय स्वाहा। जयै स्वाहा। विजयै स्वाहा। धात्रे स्वाहा। विधार्ते स्वाहा। विश्वक्षेणाय स्वाहा। विश्वक्षेणाय स्वाहा। वैकुंठनाथसाय स्वाहा। गरुणक्षाय स्वाहा। सुदर्शनाय स्वाहा। पाञ्चजन्यसखाधिपतये स्वाहा। कृष्णे स्वाहा। ॐ क्रियामूर्तये स्वाहा। ॐ अद्भ्यो स्वाहा। ॐ ध्रुवाय स्वाहा। ॐ किरीटकुण्डलाय स्वाहा। ॐ सर्वेभ्यो देवेभ्यो स्वाहा। सर्वेभ्यो ब्राह्मणेभ्यो स्वाहा। ॐ श्रीमन्महागणाधिपतये नमः स्वाहा। लक्ष्मीनारायणाभ्यां नमः स्वाहा। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। सचीपुरन्तराभ्यां नमः स्वाहा। मातपितचरणकमलेभ्यो नमः स्वाहा। इष्टदेवताभ्यो नमः स्वाहा। कुलदेवताभ्यो नमः स्वाहा। ग्रामदेवताभ्यो नमः स्वाहा। वास्तुदेवताभ्यो नमः स्वाहा। सर्वेभ्यो देवेभ्यो नमः स्वाहा। सर्वेभ्यो ब्राह्मणेभ्यो नमः स्वाहा। सर्वेभ्यो तीर्थेभ्यो नमः स्वाहा। सिद्धबुद्धसहिताय मङ्गलमूर्तये श्रीमन्महागणाधिपतये नमः स्वाहा। चलिए जल छिड़किए पुरुष सूत्र शिरु सूत्र। ॐ यथा बाणप्रहाणानां तद्देवो घातानां शान्तिरष्टपुष्टरष्टबुद्धिरस्तु कल्याणविद्धिरस्तु। आ का खीर पूड़ी। भगवान को ऐसे फेंकते हैं ना, ऐसे नहीं फेंकना चाहिए। भगवान को भोजन करा रहे हैं ना, प्रेम से खिलाना चाहिए। दीक्षा गड़बड़ कर रही है, सामने बैठे हैं ऐसे जैसे बच्चों को खाना खिलाया जाता है ना। हाँ, फेंकना नहीं है, फेंकना नहीं है, ऐसे ऐसे खिलाना। भैया थोड़ा सा आप पास में हो जाइए, आपका घी जो है बाहर गिर रहा, थोड़ा सा पास में हो जाइए। हाँ, घी तो गिरेगा, नहीं गिरेगा, गिरेगा, थोड़ा सा पास में रखिए। है कि आपका इसका छेदा कम है। अच्छा अच्छा, अगर ये कटोरी ठीक रहता ना, ये हाँ। सुई जो होता है वो तो नहीं गिरेगा। दूसरा चम्मच मंगाया जाए, ये ले लीजिए, ये आचमनी वाली लीजिए, आचमनी वाली, आचमनी जी, हाँ हाँ, इससे करिए। हाँ ठीक, घी डालिए इसमें। चलिए खीर पूड़ी आ गई। हाँ चलिए, घी और बेटा पुरुष सूत्र से, पुरुष सूत्र से शुरू करो। क्यों साकलन कितना मंगवाया था? हो गया, अब साकल नहीं मंगाना है। अरे हाँ, कौन सी पुस्तक चाहिए पूछ ले, कौन सी चाहिए। चलिए भैया खीर पूड़ी लीजिए। से करना है, खीर पूड़ी से करेंगे, से करेंगे, सूत्र शुरू करेंगे। चलिए हाथ जोड़िए, लक्ष्मी जी का ध्यान करिए। ॐ यासे श्रियं सुकृतीनां भुवनेषु लक्ष्मी पापात्मनं कृतदयां हृदयेषु बुद्धिं श्रद्धा सतां कुलजनं प्रभवा सुलज्जां तां तां नतास परिपालय देवी विष्णुः। ॐ लक्ष्मी नमः स्वाहा। ओम हिरण्यवर्णां हरिणीं 16 है ना, एक कूड़ा करना है, कितना है, कितना है? चलिए 16 आहुति करिएगा। ओम श्रीं श्रिये स्वाहा। स्वाहा। तां मावह जातवेदो लक्ष्मीं ए, वहाँ। मनपदामिनीं यस्यां हिरण्यं निन्देयं दामस्वं पुरुखानहं। नीचे नहीं डालना है, डायरेक्ट डालिए, डायरेक्ट डालिए। ए पास में जाओ, डायरेक्ट डालो, अश्वपूर्वां पास में आओ। रथमध्यां हस्तिनादप्रमोदिनीं। कुंड में डालिए, कुंड में डालिए। श्रियं देवीमुपहवे श्रीमा देवी इन लोगों का हवन सामग्री वहाँ दे दीजिए, यहाँ दे दीजिए, श्रिये स्वाहा। हवन सामग्री वहाँ दीजिए, माता जी को दीजिए। वहाँ दीजिए, वहाँ दीजिए, जो पास पास। ओम श्रीं श्रिये स्वाहा। ओम चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये। अलक्ष्मीर्मे नश्यतां त्वां वृणे। ओम श्रीं श्रिये स्वाहा। ओम आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो या अन्तरायाश्च बाह्या लक्ष्मी। ओम श्रीं श्रिये स्वाहा। ओम उपैतु मां देवसखः कीर्तिष्ठमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। ओम श्रीं श्रिये स्वाहा। ओम क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वा निर्णुद मे गृहात्। ओम श्रीं श्रिये स्वाहा। ओम गन्धद्वारां दुराधर्षां नित्यपुष्टां किरीशिणीम् ईश्वरीं सर्वभूतानां तामिहोपौहवे श्रियाम्। ओम श्रीं श्रिये स्वाहा। ओम मनसः काममाकूतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः। ओम श्रीं श्रिये स्वाहा। ओम कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं मे कुले मातरं पद्ममालिनीम्। ओम श्रीं श्रिये स्वाहा। ॐ आपासयन्तु सिद्धानि चिक्ले तव समे गृहे निजदेवीं मातरं श्रियम्बा स्वयमे कुले। ॐ सिंह श्रिये स्वाहा। ॐ आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। ॐ सिंह श्रिये स्वाहा। ॐ आद्रां यः कर्णीं यष्टिं स्वर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह। ॐ महालक्ष्मी स्वाहा। ॐ तां मावह जातवेदो लक्ष्मीपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् बिन्देयं गुरुखानहम्। ॐ सिंह श्रिये स्वाहा। ॐ यः श्रुतिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्तं च श्रीकाम सततं जपेत्। ॐ सिंह श्रिये स्वाहा। खीर है, खीर पूरी से कराओ। ॐ पद्मानने पद्मविभत्तृपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्व। ॐ महालक्ष्मी स्वाहा। ॐ पद्मानने पद्मौरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्याम्। ॐ महालक्ष्मी स्वाहा। ॐ अश्वदायी गोदायी धनदायी महाधने धनं मे जुहुतां देवी सर्वकामांश्च देहि मे। ॐ महालक्ष्मी स्वाहा। ॐ पुत्रपौत्रधनं धान्यं हस्यशरीरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। ॐ महालक्ष्मी स्वाहा। ॐ धनमग्निर्धनं वायुधनं सूर्यो धनं वसु धनमिन्द्रो बृहस्पतिर्वरुणो धनमस्मिना। ॐ महालक्ष्मी स्वाहा। ॐ वेनतेय सोमं पिब सोमं पिबतु सोऽभित्रिहा सोमं धनस्य सोमिनो मह्यं ददातु सोमिना। ॐ महालक्ष्मी स्वाहा। ॐ न क्रोधो न च मात्सर्यं न लोभो न शुभामति भवन्ति कृतपुण्यानां भक्त्या श्रीसुप्तजापिनाम्। ॐ महालक्ष्मी स्वाहा। ॐ सरसिजनिलये सरोजहस्ते धवलतरां सुगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। ॐ महालक्ष्मी स्वाहा। ॐ विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमामच्युतवल्लभाम्। ॐ महालक्ष्मी स्वाहा। ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी स्वाहा। ॐ आनन्दकर्दमः श्रीदश्चिक्लीत इति विश्रुता ऋषया श्रियः पुत्राश्च श्रीदेवी देवता मता। ॐ महालक्ष्मी स्वाहा। ॐ ऋणरोगादिदारिद्र्यं पापं च अपमृत्यवा भयशोकमनस्तापा नश्यन्तु मम सर्वदा। ॐ महालक्ष्मी स्वाहा। ॐ श्रीवर्चस्वमायुष्यमारोग्यविधाक्षोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं संवत्सरं दीर्घमायुः। ॐ महालक्ष्मी स्वाहा। जल नहीं रहेगा जलवा दे बेटा, नहीं लकड़ी डाल के जलवा दे। लोगों को दे देना, लोग बढ़िया से लगा देना। जलने लगा, जल रहा है ना। चलिए। ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभूमिगुं सर्वतः स्मृत्वा ततिष्ठदशाङ्गुलम्। ॐ नारायणाय स्वाहा। ॐ पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं भूतामृतस्वास्येशानो यदन्नेनाति। वः कथितं विप्रा विष्णोर्चरितमद्भुतं भवद्भिर्यदहं पृष्टो नराणां पुरुषोचितं स्वाहा। अत्र सङ्कीर्तिता साक्षात् सर्वपापो हरो हरिः नारायणो ऋषिकेशो भगवान् सत्त्वतां पतिः स्वाहा। अत्र ब्रह्म परं गुह्यं जगतः प्रभवाप्ययं ज्ञानं च तदुपाख्यानं प्रोक्तं विज्ञानसंयुतं स्वाहा। भक्तियोगसमाख्यातो वैराग्यं च तदाश्रयं परीक्षितमुपाख्यानं नारदाख्यानमेव च स्वाहा। प्रायोपवेशो राजर्षे विप्रशापात् परीक्षितः सुखस्य ब्रह्मर्षभस्य संवादश्च परीक्षितः स्वाहा। योगधारणयोत्क्रान्ति संवादो नारदादयो अवतारानुगीतं च सर्गः प्राधानिकोग्रतः स्वाहा। विदुरोद्भव संवाद चतुर्मेत्रयोस्ततः पुराणसंहिता प्रश्नो महापुरुषसंहिता स्वाहा। ततः प्राकृतिकः सर्गः सप्ताहे तृतीयकास्तये ततो ब्रह्माण्डसम्भूति वैराजः पुरुषो हृतयतः स्वाहा। कालश्च स्थूलसूक्ष्मश्च गति पद्मसमुद्भवः उद्धरणं भो हिरण्याक्षवधो यथा स्वाहा। ऊर्ध्वतिर्यगवाक्सर्गो उर्ध्वसर्ग तथैव च अर्धनारीनदस्याथ यतः स्वायम्भुवो मुनि स्वाहा। चतुरुपाचया स्त्रीणाम् आद्या प्रकृतिरुत्तमा सन्तानो धर्मपत्नीनां कर्दमस्य च प्रजापते स्वाहा। अवतारो भवतः कपिलस्य महात्मनः देवहूत्यास्य संवादः कपिलेन च धीमता स्वाहा। नव ब्रह्म समुत्पत्तिर्दक्षयज्ञविनाशनं ध्रुवस्य चरितं पश्चात् पृथो प्राचीनबर्हिषि स्वाहा। नारदस्य च संवादतश्च अप्रियव्रतं द्विजा नाभेस्ततो चरितऋषभस्य भरतस्य च स्वाहा। दीपवर्षसमुद्राणां गिरिनद्योपवर्णनं ज्योतिश्चक्रस्य संस्थानं पातालनरकस्थितिः स्वाहा। दक्षजन्मप्रचेतोभ्य तत्पुत्रीणां च संस्ततिः ततो देवासुरनरास्तिर्यं खगादयः स्वाहा। राष्ट्रस्य जन्मनिधनं पुत्रयोश्च यज्ञेश्वरस्य चरितं प्रह्लादस्य महात्मनः स्वाहा। मन्वन्तरानुकथनं गजेन्द्रस्य विमोक्षणं मन्वन्तरावतारश्च विष्णुर्हयशिरादयः स्वाहा। कूर्मं धान्वन्तरं नास्तिं वामनं च जगत्पते क्षीरोदमथनं तद्वत् कृतार्थे द्युः कथं स्वाहा। देवासुरमहायुद्धं राजवंशानुकीर्तनम् इक्ष्वाकुजन्म तद्वंशं सुद्युम्नस्य महात्मनः स्वाहा। हीरोपाख्यानमात्रोक्तं सारोपाख्यानमेव च स्वाहा। सूर्यवंशानुकथनं सुसाध्या दाद्यानगिगादयः स्वाहा। शोकन्यं चातुर्याते कपूर्षस्य च धीमतः खड्वाङ्गस्य च मान्धातु सौभरेशगरस्य च स्वाहा। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः स्वाहा। विष्णु सहस्र नाम से हुआ है हो। चलो करो, चलिए एक बार जल घुमा दीजिए। चलिए ओम परमात्मने स्वाहा। यस्य स्मरणमात्रेण जन्म संसार बंधनाद् विमुच्यते नमस्तस्मै विष्णवे प्रभु विष्णवे स्वाहा। नमः समस्तभूतानाम् आदिभूताय बहुवृते अनेकरूपरूपाय विष्णवे प्रभु विष्णवे स्वाहा। वैशम्पायनवाच स्वाहा। सत्त्वाधर्मान् पावनानि च सर्वशः युधिष्ठिरः सन्तनवं पुनरेवाभ्यभासत स्वाहा। युधिष्ठिरवाच स्वाहा। किमेकं देवतं लोके किं वाप्येकं परायणं स्वन्ता कं कमर्चन्ता प्राप्नोर्मानुवा शुभं स्वाहा। को धर्मः सर्वधर्माणां भवता परमो मतः किं जपन्मुच्यते जन्तु जन्म संसारबन्धनात् स्वाहा। भीष्मवाच स्वाहा। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं सुमन्नाम सहस्रेण पुरुषः सुस्थितः स्वाहा। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् सुमन्नमस्यं च यजमानस्तमेव च स्वाहा। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुमन्नित्यं सर्वदुःखातिको भवेत् स्वाहा। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवं स्वाहा। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेच्चन्नरः सदा स्वाहा। परमं यो महत्तेजा परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं स्वाहा। पवित्राणां च पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां योऽव्ययः पिता स्वाहा। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये स्वाहा। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं स्वाहा। यानि नामानि गौडानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये स्वाहा। ओम विश्वं विष्णु वखट्कारो भूतभव्य भवत्प्रभो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावना स्वाहा। भूतानां परमात्मा च मुक्तानां परमागति अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च स्वाहा। योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंह बपु श्रीमन् केशवः पुरुषोत्तमः स्वाहा। सर्व सर्व शिवस्थानो भूतादिनिधिरव्ययः संभवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वाहा। स्वयंभो शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः स्वाहा। अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभो विश्वकर्मा मनुस्त्वष्टा सविष्टो सविरो स्वाहा। अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतस्ति ककुब्धामा पवित्रं मङ्गलं परं स्वाहा। ईशानः प्राणदः प्राणो ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः स्वाहा। ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्तः कृतज्ञः कृतदात्मवान् स्वाहा। सुरेशः शरणं शर्म विश्वरेता प्रजा भवः असंवत्सरो व्यालः प्रत्ययः सर्वदर्शनः स्वाहा। अज सर्वेश्वर सिद्धि सिद्धि सर्वाधिरच्युता वृषा कबीरमे आत्मा सर्वयोगमुनिश्रिता स्वाहा। वसुर्वसुमना सत्या समात्मा संहिता समः अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृति स्वाहा। रुद्रो बहुशिरा प्रभो विश्वयोनि प्रसुतिस्रवा अमृता शाश्वतस्थानो वरारोहो महातपा सर्वगा सर्वविद्भानो विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कवि स्वाहा। लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहो चतुर्दश चतुर्भुज स्वाहा। राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाजिगा अनघो विजयो जेता विश्वयोनि पुनर्वसु स्वाहा। उपेन्द्रो वामनः पांसुरमोघ सुतिरूर्जितः अतीन्द्र संग्रह सर्गो घृतात्मा नियमो यमः स्वाहा। वेद्यो वेद्य सदा योगी वीरः माधो मधु अतीन्द्रियो महामायो महोत्साहो महाबल स्वाहा। महाबुद्धिर्महावीर्यो महाशक्ति महाद्युते अनिर्देश बपु श्रीमान मे आत्मा महादिक स्वाहा। महेश्वासो महीभर्ता श्रीनिवास सुतां गते अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पति स्वाहा। मर्जिर्दमनो हंसा सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापति स्वाहा। अमृत्यो सर्वधिक्सिंह सन्धाता सन्धिमान् स्थितः अजो दुर्मर्षण शास्तात्मा सुरारिहा स्वाहा। गुरु गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषः सृग्वाचस्पतिरुदारधे स्वाहा। अग्रणीर्गामणि श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपा स्वाहा। आवर्तनो निवृत्तात्मा संवृत संभ्रमर्दनः असंवर्तको वहनीरनीलो धरणीधर स्वाहा। सुप्रसाद प्रसन्नात्मा विश्वधिक् विश्वभुक् विभु सत्कर्ता सत्कृता साधुर्जानो नारायणो नरः स्वाहा। असंख्ययो प्रमेयात्मा विशिष्ट शिष्टकृच्छुते सिद्धार्थ सिद्ध संकल्प सिद्धिदा सिद्ध साधन स्वाहा। वृषाहि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानस्ता वियुक्ता सुसागरः स्वाहा। सुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नेकरूपो बृहद्रूपः शिपिविष्ट प्रकाशनः स्वाहा। ओजस्तेजो दुतिधरः प्रकाशात्मा प्रतापनः हृद्यः स्पष्टाक्षरो मन्त्रश्चन्द्रांशु भास्करद्युतिः स्वाहा। सुमृतांशुद्भवो भानु शतबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः स्वाहा। भूतभव्य भवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभु स्वाहा। युगादिकृतयुगावर्तोऽनेकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्राजिदनन्तजित् स्वाहा। इष्टो विशिष्ट शिष्टे स शिखण्डी नौसो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहु महीधर स्वाहा। अच्युता प्रत्या प्राणः प्राणदो वासवानुजः पाम्निधिरधिष्ठान प्रमत्तः प्रतिष्ठितः स्वाहा। स्कन्दा स्कन्धरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरा स्वाहा। अशोकस्तारणस्तारः शूरशौरिजनेश्वरः अनुकूलः शतावर्तः पद्मे पद्मिनिभीक्षण स्वाहा। पद्मनाभो अरविन्दाख्यः पद्मगर्भ शरीरभृत् मार्दिरिद्धो विद्धात्मा महाक्षो गरुडध्वजः अतुल स्वाहा। अतुल सर्वो भीमो समयज्ञो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीमान् समितिञ्जयः स्वाहा। विच्छरो रोहितो मार्गो हेतु दामोदर स महीधरो महाभागो वेगवान् वितासन स्वाहा। उद्भाक्षोभणः देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुह स्वाहा। व्यवसायो व्यवस्थान संस्थान सानदो ध्रुवः परर्दि परमस्पष्टः तुष्टः पुष्टः सुवीक्षणः स्वाहा। रामो विरामो विरजो मार्गो नेयो नयो नया वीर शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः स्वाहा। वैकुण्ठ पुरुष प्राण प्राणदः प्रणव पृथो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षज स्वाहा। ऋतु सुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः स्वाहा। विस्तारस्थावरस्थाणु प्रमाणं बीजमव्यम् अर्थो नर्थो महाकोशो महाभोगो महाधनः स्वाहा। अनिर्विष्टस्तविष्टो भूधर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रक्षमक्षामा समीहनः स्वाहा। यज्ञयुज्यो महेज्यश्च क्रतु सत्रं सतां गतिं सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञान उत्तम स्वाहा। सुव्रता सुमुखा सुप्रा सुखोदा सुखदा सुहृत् मनोहरोजित क्रोधो वीरबाहु विदारुण स्वाहा। स्वापना सौ व्यापीनेकात्मानेककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः स्वाहा। धर्मगुप्त धर्मकृत धर्मे सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्ष्मण स्वाहा। गवस्तिनेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवे एव भृत् देवेशो देवभृद्गुरु स्वाहा। उत्तरो गोपतिर्गुप्ता ज्ञानगम्यः पुरातनः शरीरभूद्भृद्भोक्ता कवीन्द्रो भूरि दक्षिणः स्वाहा। सोमपो सोमपोऽमृतपः सोमः पुरुजित्पुरुषोत्तमः विनियोज सप्तसङ्गो दासारः सात्वतां पति स्वाहा। जीवा विनीता साक्षी मुकुन्दो मितविक्रमाम्बो निधिरनन्तात्मा महोदधि सयोऽन्तकः स्वाहा। अजो महाराज स्वाभाव्यो जीतामित्तप्रमोदनः आनन्दो नन्दनो नन्दः सुप्तधर्मा त्रिविक्रमः स्वाहा। महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदश्रीपदश्रितसाधक्यो महासिंहः कृताङ्कृत स्वाहा। महावराहो गोविन्द सुखेन कनकाङ्गदी गुह्यो गभीरो गहना गुप्तचक्रगदाधर स्वाहा। वेदा साङ्गोजिता कृष्णो दीडा सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षापुष्राक्षो महासना स्वाहा। भगवान् भगवानन्दीवनवाली हलायुध आदित्यो ज्योतिरादित्यः सष्णुर्गतिसत्तमा स्वाहा। सुधन्वाखण्डपरसुरदारुणो द्रविणप्रदः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयोनिजः स्वाहा। त्रिसामा सामग सामा निर्माणं वेशं विष सन्न्यासकिच्छमा शान्तो निष्ठा शान्तिपरायणं स्वाहा। शुभाङ्ग शान्तिदा शिष्टा कुमुदा गोवलेश गोहितो गोपतिर्गुप्ता वृषभाक्षो वृषप्रियः स्वाहा। अनिर्वर्ते निवृत्तात्मा संक्षिप्ता क्षेमकृच्छवा श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमताम्बर स्वाहा। श्रीदा श्रीसा श्रीनिवास श्रीनिधि श्रीविभावना श्रीधर श्रीक्राश्रय श्रीमान् लोकाश्रया स्वाहा। स्वच्छा सङ्गा सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशय स्वाहा। उदीर्णा सर्वतः हस्ताक्षोरनीसा शाश्वतस्थिरा भूषयो भूषणो भूतिर्विशोक शोकनाशन स्वाहा। अर्चिश्चर्मानर्चिता कुम्भो विश्वात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमा स्वाहा। कालनेमिः वीरा शौरी सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिया हरि स्वाहा। कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपुर्विष्णु वीरो नन्तो धनञ्जयः स्वाहा। ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः स्वाहा। महाक्रमो महाकर्मा महातेजा महोरग महाक्रतुर्महायज्ञ महायज्ञो महावि स्वाहा। तभ्यास्वास्तव प्रिया सोतं सुतीर्थोतारणप्रियः पूर्णा पूरयिता पुण्या पुण्यकीर्तिरनामयः स्वाहा। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसु वसुमना हरिभवि स्वाहा। सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठ सन्निवास स्वयामुना स्वाहा। भूतावासो वासुदेवो सर्वासु नीलयो नलः दर्पः दर्पदो दीप्तो दुर्धरोऽथ पराजितः स्वाहा। विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्ता सतमूर्ति सतानना स्वाहा। एकोनेका सवाका किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः स्वाहा। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गति वीरः विषमाशून्यो घृताशीलश्चलश्चलः स्वाहा। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधिक सुमेधा मेधजो धन्या सुप्तमेधा धराधर स्वाहा। तेजो वृषो द्युतिधरः सर्वशस्त्रभिताम्बरः प्रग्रहो निग्रहो व्यग्रो नेकशृङ्गो गदाग्रजः स्वाहा। चतुर्मूर्तिश्चतुर्बाहु चतुर्व्यूः चतुर्गति चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात् स्वाहा। समावर्तो निवृतात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः स्वाहा। शुभाङ्गो लोकसारङ्गस्तन्तुस्तन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः स्वाहा। उद्भव सुंदर सुंदो रत्नलाभ सुलोचनः अर्को वाजन सुवाज सन शृङ्गी जयन्त सर्वविजयी स्वाहा। स्वर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधि स्वाहा। कुमुदः कुन्दरः कुन्द पर्जन्या पावनो नीलः अमृतांशोऽमृतवपुः सर्वज्ञ सर्वतोमुख स्वाहा। सुलभा सुव्रता सिद्धि सद्रो ओजी शत्रुतापनः न्यग्रोधो दुम्बरो अस्वस्थस्थाणुरन्धनिषूदनः स्वाहा। सहस्रास्ति सप्तजीवा सप्तेधा सप्तवाहनः अमूर्तिरनघो जिन्तो भयकृद्भयनाशनः स्वाहा। अनुबृहत्कृतः स्थूलो गुणभिन्निर्गुणो महान् अधृता स्वधिता स्वास्या प्राङ्वंशो वंशवर्धना स्वाहा। भारभिर्गतो योगी योगी स सर्वकामदः आश्रमश्रवणः श्यामः सुवर्णो वायुवाहनः स्वाहा। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजिता सर्वसो नियन्ता नियमो यमा स्वाहा। सत्त्ववान् सात्विका सत्या सत्यधर्मपरायणा अभिप्राया प्रिया होर्या प्रियकृत प्रीतिवर्धन स्वाहा। विहाय सकतिर्ज्योति सुरुचिरुत भुग्विभो रविर्विरोचना सूर्या सविता रविलोचना स्वाहा। अनन्तो हुतभुतभुक्ता सुगदोनेकजोग्रजा अनिर्विष्णा सदामर्षि लोकाधिष्ठानमद्भुत स्वाहा। सनातन तमः कपिलः कपिरव्यया स्वस्तिदा स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणा स्वाहा। अरुद्रा कुण्डली चक्री विक्रम्योर्जित शासनः शब्दादिगा सप्तश्वासशिरः सर्वरीकरः स्वाहा। अक्रूरापेसलो दक्षो दक्षिणक्षमनाम्बरः वीद्वत्तमो वीतभय पुण्यश्रवणकीर्तना स्वाहा। उत्तारणो दुष्कृत्यः पुण्यो दुःस्वप्ननाशनः वीरः रक्षण सन्तो जीवनः पर्यवस्थितः स्वाहा। अनन्तरूपो अनन्तर्श्रीजितमन्युर्भयापः चतुरस्थो गभीरात्मा विदिशो व्याधिशो दिशा स्वाहा। अनादिर्भुर्भो लक्ष्मी सुवीरो रुचिराङ्गद जननो जन जनमादिर्भीमो भीम पराक्रमा स्वाहा। आधार निलयो दाता पुष्पहास प्रजागरः ऊर्ध्वग सत्पथाचार प्राणद प्रणव प्रणा स्वाहा। प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः स्वाहा। भूर्भुवस्वस्तरुस्तारा सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवानः स्वाहा। यज्ञभृद् यज्ञकृद् यज्ञे यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्यमन्नमन्नाद एव च स्वाहा। आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनः सृष्टा चित् स पापनाशनः स्वाहा। देशङ्खभिन्नन्दकी चक्रे सारङ्गधन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः स्वाहा। ॐ सर्वप्रहरणायुध ॐ नमः इति स्वाहा। ॐ केशवाय नमः। ॐ नारायणाय स्वाहा। ॐ माधवाय स्वाहा। ॐ गोविन्दाय स्वाहा। ॐ विष्णवे स्वाहा। ॐ मधुसूदनाय स्वाहा। ॐ वामनाय स्वाहा। ॐ श्रीधराय स्वाहा। ॐ ऋषिकेशाय स्वाहा। ॐ पद्मनाभाय स्वाहा। ॐ दामोदराय स्वाहा। ॐ श्रिये स्वाहा। ॐ अमृतोद्भवाय स्वाहा। ॐ कमलाय स्वाहा। ॐ चन्द्रसौन्दर्ये स्वाहा। ॐ विष्णुपत्ने स्वाहा। ॐ विष्णव्ये स्वाहा। ॐ बारावरारोहाय स्वाहा। ॐ हरिवल्लभाय स्वाहा। ॐ सारङ्गण्ये स्वाहा। ॐ देवदेविकाय स्वाहा। ॐ सर्वाभीष्टफलप्रदाय स्वाहा। ॐ महालक्ष्मी स्वाहा। ॐ अस्मदाचार्याय स्वाहा। जल गुरु। महाराज जी शंकर जी का नहीं हुआ, भोलेनाथ का नहीं हुआ। 2-4 मोटर ले जाओ। जल्दी जल्दी कुछ जाओ। प्रणमामि तु देवी नराधि। हरे ओम महामायाय स्वाहा, ओम महाविष्णवे स्वाहा, ओम महालक्ष्मी स्वाहा। सब लोग स्वाहा। ओम महेश्वराय स्वाहा, ओम महामायै स्वाहा, ओम ऋग्वेदाय स्वाहा, ओम यजुर्वेदाय स्वाहा, ओम सामवेदाय स्वाहा, ओम अथर्वेदाय स्वाहा, ओम अदभयो स्वाहा, ओम जगदभयो स्वाहा, ब्रह्मणे स्वाहा, प्रजापतये स्वाहा, शिवाय स्वाहा, अनंताय स्वाहा, परमेष्ठे स्वाहा, धात्रे स्वाहा, विधात्रे स्वाहा, कर्मणे स्वाहा, मित्राय स्वाहा, वरुणाय स्वाहा, अंसुमते स्वाहा, भगाय स्वाहा, इंद्राय स्वाहा, विश्वात्मने स्वाहा, पोषणे स्वाहा, पर्जन्याय स्वाहा, तृष्टे स्वाहा, दक्षयज्ञाय स्वाहा, देवर्वसय स्वाहा, महासुताय स्वाहा, संप्रदये स्वाहा, शङ्खपतये स्वाहा, महाबाहवे नमः स्वाहा, विष्णुते स्वाहा, अनंताय स्वाहा, महारणाय स्वाहा, विश्वासने स्वाहा, सवर्णे स्वाहा, पितराष्ट्राय स्वाहा, रुद्रदेवताय स्वाहा, ध्रुवाय स्वाहा, धनाय स्वाहा, सोमाय स्वाहा, अभवत्याय स्वाहा, नल्लाय स्वाहा, अनिलाय स्वाहा, दूताय स्वाहा, प्रभृतये स्वाहा, आवृत्तये स्वाहा, ओम सवत्यै स्वाहा, द्रोणाय स्वाहा, ओम पुष्करास्वाय स्वाहा, ऋषिकेशाय स्वाहा, श्रियै स्वाहा, कात्यायन्यै स्वाहा, चामुण्डाय स्वाहा, महादेव्यै स्वाहा, महासत्यै स्वाहा, सिद्धिदायै स्वाहा, ऐं नमः स्वाहा, ॐ श्रियै नमः स्वाहा, ॐ ह्रीं नमः स्वाहा, ॐ महालक्ष्म्यै नमः स्वाहा, ॐ श्रियै नमः स्वाहा, सुधन्यै नमः स्वाहा, मेधान्यै नमः स्वाहा, प्रजात्यै स्वाहा, मत्स्यै स्वाहा, स्वाहायै स्वाहा, सरस्वत्यै स्वाहा, गौर्यायै स्वाहा, पद्मानाय स्वाहा, सच्यै स्वाहा, मेधायै स्वाहा, सावित्र्यै स्वाहा, विजयै स्वाहा, देवसेनाय स्वाहा, स्वाहायै स्वाहा, स्वाध्यायै स्वाहा, नेत्रै स्वाहा, गायत्रै स्वाहा, लोकमातृभ्यो स्वाहा, घृत्यै स्वाहा, तुष्टै स्वाहा, तुष्टै स्वाहा, आत्मना कुलदेवताय स्वाहा, गणेशाय स्वाहा, कुलमात्रै स्वाहा, शान्ताय स्वाहा, जयन्ताय स्वाहा, मंगलाय स्वाहा, ॐ मंगलाय स्वाहा, रुद्राय स्वाहा, काल्यै स्वाहा, भद्रकालै स्वाहा, कपालिने स्वाहा, दुर्गाय स्वाहा, क्षमाय स्वाहा, शिवाय स्वाहा, धात्रै स्वाहा, स्वाध्याय स्वाहा, दीप्तमानाय स्वाहा, दीप्ताय स्वाहा, सूक्ष्माय स्वाहा, बृहत्ताय स्वाहा, विमलाय स्वाहा, पराय स्वाहा, अमोघाय स्वाहा, यथदत्ताय स्वाहा, सर्वतोमुखाय स्वाहा, आनंदाय स्वाहा। आप लोग स्वाहा बोलिए तब पता चले कि आपने डाल दिया है। नंदने स्वाहा, शक्तै स्वाहा, महासूक्ष्मै स्वाहा, कालिन्यै स्वाहा, भरताय स्वाहा, ज्योतिषे स्वाहा, ब्रह्मणे स्वाहा, महेश्वराय स्वाहा, कौमार्यै स्वाहा, वैष्णव्यै स्वाहा, वाराहयै स्वाहा, इंद्रायै स्वाहा, चंडिकै स्वाहा, वृद्धायै स्वाहा, ललजाय स्वाहा, विसुन्ताय स्वाहा, शान्ताय स्वाहा, कात्यायन्यै स्वाहा, रक्तक्षाय स्वाहा, ॐ रक्तक्षाय स्वाहा, ॐ प्रीतिन्यै स्वाहा। ओम लकड़ी डाल दीजिए, जलती रहे कुंड। हम तो उधर क्या होते हैं, सुसु करने गए क्या? गुरु जी कहाँ गए? हमको का पता, हमको तो नहीं पता। हाँ, मैं गुरु जी को दूंगा आपको। प्रभृत्याय स्वाहा, कौमार्याय स्वाहा, कान्ताय स्वाहा, विशित्यै स्वाहा, प्रेते स्वाहा, श्रीवृत्याय स्वाहा, श्रद्धाय स्वाहा, क्षमाय स्वाहा, प्रियाय स्वाहा, विद्याय स्वाहा, मोहिन्ये स्वाहा, यशोवंताय स्वाहा, विभावत्याय स्वाहा, शरण्ये स्वाहा, कुलिकाय स्वाहा, ईश्वराय स्वाहा, सिद्धरेश्वराय स्वाहा, दौपनाय स्वाहा। तो भैया छूटना नहीं चाहिए, ध्यान रखें, एक एक आहुति छूटना नहीं चाहिए। ओम कांताय स्वाहा, ओम नित्याय स्वाहा, नित्याय स्वाहा, ओम श्रद्धाय स्वाहा, क्षमाय स्वाहा, क्रियाय स्वाहा, विद्याय स्वाहा। किसी को पानी वानी पीना होगा तो उठ के पीजिएगा, यहाँ मत बैठे बैठे पीजिएगा। पीना तो नहीं है किसी को? पानी वानी तो नहीं लेना है आपको? मुख्य यजमान जी हमारे, पानी तो नहीं लेना? ओम विद्याय स्वाहा, मोहिन्यै स्वाहा, यशोवंताय स्वाहा, विभावत्याय स्वाहा, सलिलाय स्वाहा, सलिलाय स्वाहा, ईश्वराय स्वाहा, सिद्धेश्वराय स्वाहा, द्वैपायनाय स्वाहा, भरद्वाजाय स्वाहा, मित्राय स्वाहा, सनकाय स्वाहा, गौतमाय स्वाहा, सुमत्पत्ते स्वाहा, त्वादुष्टे स्वाहा, सनकंदाय स्वाहा, देवलादाय स्वाहा, वृषाय स्वाहा, ध्रुवाय स्वाहा, ओम सनातनाय स्वाहा, वशिष्ठाय स्वाहा, शवनाय स्वाहा, पुष्कराय स्वाहा, सनत्कुमाराय स्वाहा, पंडवे स्वाहा, नेत्राय स्वाहा, खंगवे स्वाहा, मित्राय स्वाहा, वामदेवाय स्वाहा, समुद्राय स्वाहा, जैमिनी नमः स्वाहा, वेदवे स्वाहा, पिप्पलादाय स्वाहा, पराशराय स्वाहा, गर्गाय स्वाहा, वैश्वंताय स्वाहा, मार्कंडेय स्वाहा, मृकंडाय स्वाहा, लोमसाय स्वाहा, कुलाय स्वाहा, पुरस्ताय स्वाहा, कुल्हाय स्वाहा, बृहस्पत्ये स्वाहा, जमदगुणे स्वाहा, जमदगराय स्वाहा, गालवाय स्वाहा, गालवाय स्वाहा, यज्ञवालकाय स्वाहा, ओम ध्रुवासिनी स्वाहा, ओम सौरभे स्वाहा, जावालिके स्वाहा, वाल्मीकि स्वाहा, बृहत्कछाय स्वाहा, इंद्रप्रदे स्वाहा, वीरमित्राय स्वाहा, जलन्ये स्वाहा, साकल्ये स्वाहा, वृद्धदानाय स्वाहा, ओम बालकाय स्वाहा, कृपाचार्याय स्वाहा, सुकर्मणे स्वाहा, कौशल्याय स्वाहा, ब्रह्मणे स्वाहा, ब्रह्मत्ये स्वाहा, ईश्वराय स्वाहा, दक्षिणे स्वाहा, वैष्णव्यै स्वाहा, महिमाग्रे स्वाहा, सप्तजीवाय स्वाहा, इंद्रवृत्ते स्वाहा, प्रजावक्ते स्वाहा, ब्रह्मार्जुने स्वाहा, जठराग्ने स्वाहा, लोकनाथे स्वाहा, सूर्याय स्वाहा, वेदांगाय स्वाहा, भुवने स्वाहा, इंद्राय स्वाहा, खड़ाय स्वाहा, धनुस्ते स्वाहा, यमाय स्वाहा, अंशुमते स्वाहा, हिरण्यते स्वाहा, दिवाकराय स्वाहा, मित्राय स्वाहा, विष्णवे स्वाहा, शंभुवे स्वाहा, गिरिशाय स्वाहा, भगवते स्वाहा, अहिबुधाय स्वाहा, पिनाकपाण्ये स्वाहा, अपराजिताय स्वाहा, मुनीश्वराय स्वाहा, कपालिने स्वाहा, विशस्पतये स्वाहा, कुंदराय स्वाहा, वीरभद्राय स्वाहा, अश्नि कुमाराय स्वाहा, अहवदये स्वाहा, प्रवृत्ते स्वाहा, रुद्राय स्वाहा, प्रभताय स्वाहा, विभवाय स्वाहा, परिवाहनाय स्वाहा, धराय स्वाहा, अधवये स्वाहा, अग्नये स्वाहा, वायवे स्वाहा, आकाशाय स्वाहा, हिरण्यनाथाय स्वाहा, पुष्पंजाय स्वाहा, धौरणाय स्वाहा, विसंगणे स्वाहा, वरदाय स्वाहा, अगस्ताय स्वाहा, मानवे स्वाहा, कश्यपाय स्वाहा, दोत्रै स्वाहा, भूते स्वाहा, विदुगाय स्वाहा, मृत्युंजय स्वाहा, ओम वीरसेनाय स्वाहा, पितृवर्णे स्वाहा, अत्रे स्वाहा, मेधातिथि स्वाहा, ओम अत्रे स्वाहा, मेधातिथि नमः, अरिष्टनेमिने स्वाहा, अंग्रेयसाय स्वाहा, इंद्रप्रदाय स्वाहा, इंद्रवाहने स्वाहा, पिपीलदायाय स्वाहा, नारदाय स्वाहा, अष्टसेनाय स्वाहा, अष्टरुणाय स्वाहा, कपिलाय स्वाहा, कर्दमाय स्वाहा, गरिगिरीशे स्वाहा, ओम कृतवे स्वाहा, प्रचेतसे स्वाहा, उग्राय स्वाहा, रजमंडने स्वाहा, श्रुतदेवाय स्वाहा, गणदेव्यो स्वाहा, विद्यादेवीभ्यो स्वाहा, सप्तसागरेभ्यो स्वाहा, रक्षेभ्यो स्वाहा, रक्षेभ्यो स्वाहा, रक्षेभ्यः स्वाहा, गंधर्व्यो स्वाहा, पिशाचेभ्यो स्वाहा, गंधर्वे स्वाहा, गुणकेशाय स्वाहा, सत्रे स्वाहा, औषधिन्ये स्वाहा, भूताग्ने स्वाहा, हृदय मध्य चतुर्भुषाय स्वाहा, ओम महामायै स्वाहा। ओम यथावाणप्राणानां कर्तव्यार्कभ्यो तद्देवघातानां शान्तिरस्तु पुष्टिरस्तु बुद्धिरस्तु कल्याण बुद्धिरस्तु। चलिए, ओम श्रीमन्महागणाधिपतये नमः स्वाहा। चलिए, लक्ष्मी नारायणाभ्याम नमः स्वाहा। हमारे यजमान जी कहाँ ध्यान है? ओम श्रीमन्महागणाधिपतये नमः स्वाहा, लक्ष्मी नारायणाभ्याम नमः स्वाहा, उमा महेश्वराभ्याम नमः स्वाहा, वाणी हिरण्यगर्भाभ्याम नमः स्वाहा, सखीपुरन्तराभ्याम नमः स्वाहा, मातृपितचरणकमलेभ्यो नमः स्वाहा, इष्टदेवताभ्यो नमः स्वाहा, कुलदेवताभ्यो नमः स्वाहा, ग्रामदेवताभ्यो नमः स्वाहा, वासुदेवताभ्यो नमः स्वाहा, स्थान देवताभ्यो नमः स्वाहा, सर्वेभ्यो देवेभ्यो नमः स्वाहा, सर्वेभ्यो ब्राह्मणेभ्यो नमः स्वाहा, सर्वेभ्यो तीर्थेभ्यो नमः स्वाहा, सिद्धबुद्धि सहिताया मंगलमूर्ते श्रीमन्महागणाधिपतये नमः स्वाहा। ओम केशवाय स्वाहा, माधवाय स्वाहा, नारायणाय स्वाहा, गोविंदाय स्वाहा, मधुसूदनाय स्वाहा, त्रिविक्रमाय स्वाहा, वामनाय स्वाहा, श्रीधराय स्वाहा, ऋषिकेशाय स्वाहा, पद्मनाभाय स्वाहा, दामोदराय स्वाहा, श्रियै स्वाहा, अमृतोद्भवाय स्वाहा, कमलाय स्वाहा, चंद्रसुंदरै स्वाहा, विष्णुपत्न्यै स्वाहा, विष्णुभ्यै स्वाहा, वारावराय स्वाहा, हरिवल्लभाय स्वाहा, सारंगाय स्वाहा, देवदेविकाय स्वाहा, लोकसुंदराय स्वाहा, वासुदेवाय स्वाहा, शंकर्षणाय स्वाहा, प्रद्युम्नाय स्वाहा, अस्मदाचार्याय नमः स्वाहा। ओम विष्णवे स्वाहा, ओम नमो भगवते वासुदेवाय स्वाहा, ओम नमो नारायणाय स्वाहा, सर्वेभ्यो देवेभ्यो नमः स्वाहा। जल छिड़किए। एक थाली ले लेना, उसमें संकल्प लेंगे, उसमें रखा देंगे। थाली देख लो, कोई थाली है। चलिए, जो सब लोग हवन कर रहे थे ना, सब लोग संकल्प लेंगे। जो आपने हवन किया, हवन की दक्षिणा रात में रख लेना है और दक्षिणा रख करके सारा फल प्राप्त हो। हवन की दक्षिणा, आचार दक्षिणा संकल्प लेना है। हरि ओम। पूर्वोच्चारित ग्रह गुण विशेषण विशिष्टायाम शुभ पुण्य तिथो हो। अपना नाम सब लोग अपना नाम लेंगे। पूर्वोच्चारित ग्रह गुण विशेषण विशिष्टायाम शुभ पुण्य तिथो हो। अपना नाम, अपना गोत्र, सर्वविध कल्याण हित्यर्थे। सब लोग भगवान से कहिए कि भागवत में यजमान एक थे ही पूजा है, हैं? जरूरी नहीं कि आपने भागवत नहीं सुना तो आपको पुण्य नहीं है। आप किसी भी रूप में आपने भागवत में भाग लिए, चाहे जो भी सेवा मिली हो, उस सेवा के ही द्वारा मुझे भगवान सारा फल प्राप्त करे और मेरी मनोकामना को पूर्ण करे और लक्ष्मी की कृपा बनाए रखे। ओम पूर्वोच्चारित ग्रह गुणगण विशेषण विशिष्टायाम शुभ पुण्य तिथो। अपना नाम, अपना गोत्र, श्रुति स्मृति पुराणोक्त पुण्य फल प्राप्त सर्वविध कल्याण हेतुर्थे भागवत ज्ञान यज्ञ सह सहभागिता संपूर्ण फल प्राप्त होमाख्येन संपूर्ण फल प्राप्त थे ब्राह्मण दक्षिणाय तुद्धमहं प्रददे। ये थाली में दे दीजिए। चलिए, सबके ऊपर जल छिड़किए। ओम यथावाण प्रहाणानां तद्वारक भवे तद्देव घातानां शांतिरस्तु पुष्टिरस्तु बुद्धिरस्तु कल्याण बुद्धिरस्तु। हाँ, पूर्णाहुति कराए। मान गए, हिम्मत है आप। नहीं मारे, पूरी रात की है। कभी मौका मिलेगा फिर दोनों लोगों का टक्कर होगा महाविद्या का। प्रणाम करना है। इंद्राय नमः, शक्राय नमः। खड़े हो जाइए, जाकर के गोपाल जी को प्रणाम करिए। आकर के कलावा बंधवा लीजिए हाथ में और आप लोग अपने अपने कामों में पुनः निवृत्त हो जाएं। हमारे यजमान जी पूर्णाहुति का संकल्प लें। आप खड़े रहिए, लीजिए। पूर्णाहुति का संकल्प। इसमें साकल रख लीजिए, साकल हवन सामग्री थोड़ा सा रख लीजिए, थोड़ा सा बहुत। ये ले लीजिए ना, वो लोग लिए हैं, थोड़ा सा ले लीजिए। यहाँ की बाहर बैठने की प्रथा अलग है, यहाँ और हरियाणा में भी देखे हम। नहीं डालना है बेटा, ऐसे नहीं डालना है। देखिए नियम ये है, स्वा का मतलब भगवान का मुंह खुला, हा का मतलब मुंह बंद हो गया। तो हवन करने में अग्नि का ही महत्व है, बाहर बैठ के करने का कोई मतलब नहीं है। ये जानिए, नियम ये है। हम करेंगे तो वो करेंगे। हाँ चलिए कोई बात। जो हवन सामग्री आप लोग लिए थे उसको डालिएगा नहीं, पूर्णाहुति के बाद डालिएगा, ठीक है? पूर्णाहुति के बाद। इसका नियम डायरेक्ट हवन करने का है, चाहे 108 बार ही करिए, उसमें यज्ञ कुंड में बैठ के हवन करना चाहिए, तब जाके सारा फल मिलता है। अन्यथा आप बाहर करते रहिए, कोई मतलब नहीं। भगवान को चढ़ा दीजिए। चलिए बाबूजी, मुख्य यजमान जी संकल्प लीजिए। कुसा लीजिए। इसमें कुछ नहीं, इसमें कुछ विशेष दक्षिणा रखना है, फिर गुरुजी को जाएगा। विशेष कुछ दक्षिणा रख लीजिएगा विशेष रूप से, फिर वो गुरुजी को चला जाएगा। ग्रहगुणगण विशेषण विशिष्टायाम शुभ हो। अपना गोत्र, अपना नाम, बेटी का नाम, सपुत्रस्य सभी बच्चों का नाम, बांधवों का नाम, भाइयों का नाम, बच्चियों का नाम सबका लेना है। सपुत्रस्य सबांधवस्य बड़ी भाता का नाम लेना है। भ्रातस्य सपरिवारस्य श्रुति स्मृति पुराणोक्त पुण्य फल प्राप्त्यर्थम पितृमोक्ष हेत्वर्थे सर्वे जनानाः कल्याण हेत्वर्थे प्राप्त लक्ष्मी प्राप्त्यर्थम चिरकाल संरक्षणार्थम मा लोके वां सभायां राजद्वारे कार्यालय क्षेत्रे शिक्षा क्षेत्रे व्यापारे न्यायालये सर्वत्र शोभ विजयलाभादि प्राप्त्यर्थम आदिदैविकाध्यात्मिक त्रिविद्तापोपशमनार्थम धर्म अर्थ काम मोक्ष चतुर्विध पुरुषार्थ द्वारा सर्वविध कल्याण हेत्वर्थे श्रीमद् भागवत महापुराण सप्ताह ज्ञान यज्ञ संपूर्ण पूर्णाहुति कर्म महम करिष्ये। उसी परात में रख लीजिए, इसमें हवन सामग्री है। चलिए उसमें थोड़ा सा जल छिड़किए नारियल में। ओम चंदन लगाइए। पूर्णमिदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। हरि ओम कृष्णाय वासुदेवाय। खड़े हो जाइए सब लोग, अगल बगल जो परिवार के हैं आ जाएं पास में सब लोग। ओम थोड़ा थोड़ा सबको साकल दे दीजिए, जो सकल आकल रखा हुआ है अगल बगल थोड़ा थोड़ा अपने अपने पात्र में सब लोग ले लेना है। हरि ओम। रुक जाइए, रुक जाइए। क्षेत्रपाल बलि पूरा सब लोग लिए रही है, डालेंगे कोई नहीं अभी। फिर ओम ओम सत्याशासन पदधेस्ते सप्तसंविदा कृताः देवायं तन्वानाम् अवधं पुरुखं पशुं ओम पूर्णाहुति प्रार्थना पूर्वकां नमस्करोमि। रख दीजिए, नीचे रख दीजिए, कोई नहीं डालेगा। चलिए बत्ती जलाइए चारों, चारों सबको माचिस दे दीजिए, अपने अपने सामने जो बत्ती है उसको जलाएंगे। अरे यार इसमें क्या उल्टा सीधा लिखा है। जल्दी है वो प्रसाद लेकर के जा सकते हैं, क्योंकि अभी समय लगेगा। ठीक है, यजमान परिवार तो है ही है, जो बाहर से आए हैं जिनको जल्दी है वो प्रसाद लेकर के जा सकते हैं। आरती नहीं होगा अभी, अभी तर्पण मार्जन होगा, तर्पण होगा। अभी 2 घंटे समय। कुछ खाए पिए हैं आप लोग कि नहीं? चाहिए तो नहीं ना भोजन? माता जी आप कुछ लिए रहिएगा एनर्जी ड्रिंक। आप बगल में खड़े रहेंगे तो हमको बल मिलेगा। चलिए चलिए, बलिदान चावल लीजिए हाथ में, बेटा सारा दीप बलिदान जला दो। इधर भी उधर रख को जला दो। सारा बलिदान इसको भी जलाना, उसको भी जलाना, पहले जला के वहाँ रखे रहो। चलिए हाथ जोड़िए। ओम ध्येयं सदा समितिमण्डलमध्यवर्ती नारायणो सरसजालं सन्नविष्टां केवलवान्नकुरुकुण्डलवाङ्किरीटिं बाणे हिरण्यवपुरं घृतशङ्खचक्रवो। ॐ एकतन्त्रेण ॐ इन्द्राय सांगाय सपरिवाराय सायुधाय सदिकाय सदीकृतसमागबलिं भक्ष्य समर्पयामि। बोलिएगा भो इन्द्रादि दश दिक्पाल बलिं भक्ष मम सकुटुम्बस्य सपरिवारस्य आयकर्ता क्षेमकर्ता शांतिकर्ता पुष्टिकर्ता वरदो भव। एक एक दीपक में थोड़ा थोड़ा चावल चारों तरफ छोड़ दीजिए। कहानी जलाओ, कपूर थोड़ा सा लगा लो। हाथ जोड़ना है। ओम दश दिक्पालाः सांगाः सपरिवाराः सायुधाः एकदधिमाकबलिं भक्ष समर्पयामि। भो दश दिक्पालाः दिशं रक्ष बलिं भक्ष मम सकुटुम्बस्य सपरिवारस्य आयकर्ता क्षेमकर्ता शांतिकर्ता पुष्टिकर्ता वरदो भव। दाहिने हाथ में जल लेना है, खड़े खड़े आसन में ही छोड़ना है, खड़े खड़े ही वहीं पे छोड़ना है, ऐसे छोड़ दिया जाना है। ओम चलिए जनेऊ सही कर लीजिए, हाथ में दाहिने हाथ में जल ले लीजिए। अनेना बलिदानेन दश दिक्पालाः प्रियंतां नमः। चलिए बेटा क्या कर रहे हो, तुम्हारी बुद्धि काम नहीं कर रही है। हम क्या बोले हैं तुमको, जो इधर रखा है उसको जलाना है, तुम वहाँ क्यों जला रहे हो? इसको जला, तुम्हारा दिमाग काम नहीं कर रहा है। नहीं समझ में आता एक कदम नहीं बढ़ाना बिना पूछे, लेकिन गलत नहीं करना है। चलो उसको जलाओ। चलिए एक दीपक और बगल में कटोरा हटाइए, वहीं पे रख करके एक दीपक जलाइए, जल छोड़ दीजिए। प्रियंताम नमः, कटोरा नीचे हटाइए, एक दीपक वहाँ जलाइए। जितना थाली में रखा है दीपक जलाओ, नहीं अभी एक डंडा मारेंगे सही हो जाओगे। बुद्धि कम काम करती है। आश्रम में कहेंगे पढ़ने के लिए तो पढ़ोगे नहीं, दिन भर फ्री फायर खोलोगे। चलो एक दीपक जलाइए, 5 दीपक खटाखट जलाओ। दीपक जला, एक ठो जला के दे दो ना, 4 घंटे लगा रहे हो। पकड़े के लिए हरि ओम। सब लोग हाथ जोड़िए, दीपक रख दीजिए वहीं पे अपने सामने जहाँ से कटोरा हटाए हैं, ऊपर ऊपर। चलिए चावल लीजिए हाथ में जोड़िए, सूर्य भगवान से प्रणाम करिए नवग्रह भगवान से। ओम सूर्यादि नवग्रहेभ्यो सायुधेव सदिवा एक दधिमाखं बलिं समर्पयामि। बोलिए भो सूर्यादि नवग्रह बलिं भक्ष मम सकुटुम्बस्य सपरिवारस्य आयकर्ता क्षेमकर्ता शांतिकर्ता तुष्टिकर्ता पुष्टिकर्ता वरदो भव। चावल छोड़ दीजिए दीपक के पास, दाहिने हाथ में जल लेना है। अनेन अनेन बलिदानेन सूर्यादि नवग्रह प्रियंताम नमः छोड़ देना है। चलिए दूसरा दीपक दीजिए, एक 64 योगिनी के लिए, एक नवग्रह भगवान के लिए, एक प्रधान पीठ के लिए, एक वास्तु भगवान के लिए। 4 दीपक रखिए सामने, थाली सहित रख लीजिए, रख दीजिए वहीं पे, हाँ बीचों बीच कहीं रख लीजिए, उसी थाली में रख दीजिए। चलिए चावल ले लीजिए पर्याप्त मात्रा में। ॐ गजाननाद चतुर्खष्टियोगिनीः साक्षात् वास्तुमण्डल देवताः सूर्यादिनवग्रहमण्डल देवताः प्रधानपीठस्य सर्वतो भद्रमण्डल देवताः सायुधेभ्यः सशक्तिकेभ्यः एतदधिमाखबलिं भक्ष्य समर्पयामि। बोलिए भो व्यासपीठस्य सर्वेभ्यो देवेभ्यो आवाह्य देवी देवताः बलिं भक्ष मम यजमानस्य सकुटुंबस्य आयुकर्ता। मम का मतलब सब लोग अपना अपना नाम लेंगे, गोत्र लेंगे। मम सकुटुंबस्य आयुकर्ता क्षेमकर्ता शांतिकर्ता तुष्टिकर्ता पुष्टिकर्ता वरदा भव। छोड़ देना है इसी दीपक के पास, नीचे छोड़ देंगे, दीपक नहीं बजना चाहिए। दाहिने हाथ में लीजिए लीजिए। अनेन गजाननादि चतुर्षष्टियोगिनीः वास्तुमण्डल देवताः नवग्रह मंडल देवताः प्रधानपीठस्य सर्वतो भद्रमण्डल देवताः पीठस्य सर्वे मंडल देवताः बलिदानेन प्रीयन्तां नमः। सामने देख करके वेदियों को सामने जल को छोड़ देना है। इधर जो वेदी है ना, ये सामने वेदी है ना, यहाँ देख करके सामने जल छोड़ देना है। चलिए क्षेत्रपाल का जलाइए, इसको ले जाने वाला कोई है? चलिए जलाइए खट से। क्षेत्रपाल ये रखा है, महाराज कहाँ है? कौन महाराज? खट से तुम जलाओ, नहीं तुम्हारा हम बाल कपड़े कल निकलेंगे अब। चलिए भैया आ जाने दीजिए। संकल्प लीजिए, तब तक सामने रखिए। इसमें कुछ दक्षिणा रख लीजिएगा, जो ले जाएगा उसी को दे दिया जाएगा। इसे विशेष रूप में रख लीजिएगा, जो उसको ले जाना है उसको दे दीजिएगा। ॐ पूर्वोच्चारित ग्रह गुणगण विशेषण विशिष्टायां शुभ पुण्यतिथोः गोत्राः नाम्न्यः पुत्रीः सपरिवारस्य सभी परिवार सभी बांधवों का नाम श्रुति स्मृति पुराणोक्त पुण्य फल प्राप्त्यर्थम समस्तो भूत प्रेत पिशाच डाकिनी शाकिनी यक्षिणा पिशाच सहित क्षेत्रपालः बलिदानेन महं करिष्ये। छोड़ दीजिए इसी में, इसे क्षेत्रपाल वहाँ रखिए, सामने जजमान के सामने रखिए इसको। इसी में रख दीजिए, जल घुमाइए। इसमें समस्त भूत प्रेत पिशाच सबको आवाहन किया गया था ना, और सब सारे देव चलिए क्षेत्रपाल हाथ जोड़िए। नमामि क्षेत्रपालम का। 2 मिनट रुक जाइए, उसको आने दीजिए, इसको ले जाने दीजिए। पहले पूजा कर लीजिए सरकार, पूजा कर लेंगे फिर इसके बाद फिर आता रहेगा। किसी एक उद्धव भैया को बोल दीजिए। कोई भी हटा के कोई भी घर परिवार का ना हो कोई। तुरंत आओ, तुरंत। तुरंत आओ यहाँ। अभी मत हो गया अब काम नहीं। चलिए सब लोग हाथ जोड़िए, तब तक पूजन होता रहे। अरे ओम चावल लीजिए। ओम नमामि क्षेत्रपालम दा भूत प्रेत गणादिदा पूजां बलिं गृहाणे मे सिद्धिं सुप्रदतः पूर्ण आयु आरोग्यं मे देहि निर्घ्ने कुरु सर्वदा मां भद्रं पातु मे पापं मा सन्देश समितं पुत्र पौत्र हि देहि धनं धानं सर्वस्य कामे सौभाग्य संपदा भूत प्रेत सुखावह। क्षेत्रपाल देवताभ्यो नमः। वर्मा जी घर के आगे छोड़ के आना। अभी नहीं, रुक जाइए, अभी बताए जाएंगे, अभी रुक जाइए। कैसे करेंगे? यजमान में बैठ जाइए दोनों लोग, इनके सर पे ऐसे गोल गोल घुमा करके 3 बार ऐसे लेकर के चले जाइएगा, ठीक है? इसको कोई देखिएगा नहीं, आप लोग सब लोग आंख बंद करिएगा। सब लोग चावल ले लीजिए। ओम सब लोग हाथ जोड़िए। बाबू जी बैठ जाइए, आप यजमान जी, मुख्य यजमान जी बैठ जाइए, सब लोग बैठ जाइए, आसन के पास बैठ जाइए। रास्ता इनको दे दीजिएगा, कोई छुएगा नहीं। ओम क्षेत्रपालाः। बोलिए भो क्षेत्रपालाः डाकिनी शाकिनी भूत प्रेत वेताल पिशाच सहित इमं बलिं समर्पयामि। बोलिए भो क्षेत्रपालाः दिशं रक्ष बलिं भक्ष मम अपना नाम गोत्र सकुटुंबस्य सपरिवारस्य आयकर्ता शांतिकर्ता तुष्टिकर्ता पुष्टिकर्ता वरद भव। सब लोग चावल छोड़ दीजिए सामने। दाहिने हाथ में जल लेना है मुख्य यजमान। अनेना श्रुतार्चनेन क्षेत्रपाल बलिदानेन पूजन प्रियंताम नमः। छोड़ देना है। सब लोग बैठ जाइए आंख बंद करके। पंडित जी इसको उठाइए, ऐसे गोल गोल घुमा करके एक बार ले जाइए। ओम। हाँ, आप लोग आंख बंद कर लीजिए सब लोग। ओम। रास्ते में लोग बैठे हैं, उनको हटाइए। मीडिया वाले भी हैं, वो रास्ता वहाँ से खाली करिए, वही रास्ता जाएंगे ना। चलिए ले जाइए। जल लो, जल लो, जल जल खट से उठाओ इनको, छिड़कते हुए वहाँ तक जाओ, वहाँ तक यहाँ छिड़कते चले जाइए। ओम देवो शांतिरंतरिक्षं शांति पृथिवी शांतिरापः शांति ओषधयः शांति वनस्पतिः शांति। बस हो गया, आ जाओ, वापस आ जाओ। वनस्पतिः शांति, उधर से सब कुछ छिड़कती है। ओम देवो शांतिरंतरिक्षं शांति पृथिवी शांतिरापः शांति ओषधयः शांति वनस्पतिः शांति विश्वे देवाः शांति शांतिरेव शांति। बोले भागवत भगवान की। चलिए खड़े हो जाइए सब लोग। अपने अपने हाथ में हवन सामग्री ले लेना है। ॐ पूर्णमिदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवं प्रशिष्यते। ॐ जय जय श्री राधारमण जय जय नवल किशोर जय गोपी चितचोर प्रभु जय जय माखन चोर। कृष्णाय वासुदेवाय हरे। कपड़ा बचाइएगा, दीपक जल रहा है सब लोग। कृष्णाय वासुदेवाय हरे परमात्मने प्रणत क्लेशनाशाय गोविंदाय नमो नमः। चलिए आप नारियल उठाइए, बीचों बीच गाड़ना है, ठीक है? इसके बाद डालेंगे उसको। ओम पूर्णमिदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते पूर्णाहुत्यै नमः। चलिए घी की धारा डालिए। ओम सुरुआ लगाइए एक हाथ में, एक हाथ से घी डालिए, एक हाथ से सुरुआ लगाइए जो जिससे कर रहे थे, हाँ, दूसरे हाथ से डालिए। ओम वसोः पवित्रम सहस्रधारं वसोः पवित्रेण शतधारेण कामधुचः। ओम पवित्रेस्तु शतधारं वसोः पवित्रेण सहस्रधारं देवस्त्वा सविता पुनः वसोः पवित्रेण शतधारेण कामधुचः। पूर्णाहुति कृते स्वाहा। अपने तरफ करके पलट दीजिए, जल घुमाइए, हाँ सब डाल दीजिए। अब जो बचा है अब डाल दीजिए। ये होता है संस्कृत। अब जैसे आप लोगों ने हवन किया, आप डालते रहिए, कोई मतलब नहीं। इसी तरह हवन में डालना चाहिए। जल घुमाइए, परिक्रमा लगाइए, चारों तरफ रास्ता खाली करिए। ओम तीर्थानि प्रचरन् शिखा हस्तान खंग्रे। आराम से माता जी के साथ में ले जाइए। ऐसे साथ छोड़ेंगे? ऐसे भाग रहे थे, पीछे कोई दौड़ा रहा है। बुढ़ापा में साथ मत छोड़िए भाई। उसी रूम में बैठना, जो ये वाला गेट है ना, उसी रूम में मैं रात बैठा। हाँ, दोनों लेके आइए। मैं कहीं जो कह रहे हो वो आप हरि ओम। तो बस ओम। आप लोग भी घूम जाइए, पीछे पीछे माता जी के लग जाइए अपने अपने जोड़े के साथ। जो जोड़ा नहीं, आगे पीछे। बिटिया रानी मम्मी के साथ हो जाओ। ओम। बेटा इसको रास्ता से खाली करो, इतना खुद बुद्धि लगा लिया करो। तुम इतने डांटने के बाद हमारे यजमान की कहानी मानते हो तो तुम कैसा करो। हाँ, चार परिक्रमा, भगवान विष्णु की चार परिक्रमा। ओम तीर्थानि प्रचरन्ति शिखाहसानि खङ्ग्रिणः तेखागुं सहस्रयोजने वधनमानि तन्वसि यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणायां पदे पदे। हाँ, छींक दी हराम को। तुम और भाभी दोनों लोग इतना ज़्यादा छींक आती है ना, कुछ काम करने आएंगे दोनों ऐसा छींकेंगे ना पूरा सब। प्रसाद चावल लेने में क्या जाता है? 2 मिनट। पूर्वोच्चारित ग्रह गुणगण विशेषण विशिष्टायां सुपुण्यतिथौ नाम गोत्राः आचाकानां पुत्रोत्पन्नः कपिलान्तर्पणोपरान्ते गोदान कर्म महं करिष्ये वा कारिष्ये। छोड़ दीजिए, कह रहे हैं यहाँ से एक बार करा दीजिए, फिर उधर बाद में हम करेंगे। यहाँ एक बार शांत कराने के लिए भैया तो बोले छोड़ दीजिए। हाँ वही वही महाराज जी कह रहे हैं, वही कह रहे हैं। चलिए चलिए ओम जज्जाग्रतो, चलिए गुस्सा से जल छिड़क दीजिए एक बार। ओम जज्जाग्रतो दूरमुदयति देवं तदुषस तथैवैति दूरंगमं ज्योतिखं ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु संकल्प सिद्धिरस्तु। चलिए आसन के पास जल छोड़िए, मस्तक में लगाइए, पीछे हट जाइए, प्रणाम करिए। ओम इंद्राय नमः, शक्राय नमः। चलिए प्रणाम कर लीजिए, मत्था टेक करके प्रणाम करना है। सब लोग जहाँ बैठे हो मत्था टेक करके प्रणाम करना है। ओम मंत्रार्था सफला सन्तु पूरा सन्तु मनोरथा शत्रूणां मिथुनाशस्यो मित्राणां उदयस्तवः श्रीवर्चस्वमायुष्यं रोपते धनं दानं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। बोले भागवत भगवान की, यज्ञ नारायण भगवान की जय। चलिए आरती, आरती। इसके बाद आरती के बाद भस्म धारण, आरती कर लें। इसके बाद अपने अपने पात्र में दीपक बनाना चाहें बना लीजिए, नहीं हमारे मुख्य यजमान बना लीजिए। हाँ करें, अलग अलग ना कराएं सब। नहीं नहीं बिल्कुल आप ले लीजिए, यजमान जी को दीजिए। चलो चला दो बेटा खट से, तुम सोचा ना करो एकदम। जो जहाँ है वहीं खड़े हो जाएंगे और यहाँ से ऐसे देखेंगे, ठीक है। ओम युगं हविः व्रजनं मे वसुदसवीरगं सर्वगणगं स्वस्तये आत्मसनि प्रजासनि पशुसनि लोकसन्निवासनि गृहिं प्रजां बहुरां मे करोत्वन्नं पयोरेको अस्मात् सुहृदः। ओम जय जगदीश हरे स्वामी जय दीनानाथ हरे भक्तजनों के संकट दास जनों के संकट क्षण में दूर करे। ओम जय जगदीश हरे। जो गावे फल पावे दुख विन से मन का स्वामी दुख विन से मन का सुख संपत्ति घर आवे श्याम सुंदर घर आवे कष्ट मिटे तन का। ओम जय जगदीश हरे। मात पिता तुम मेरे शरण गहुम किसकी स्वामी शरण गहुम किसकी तुम बिन और न दूजा प्रभु बिन और न दूजा आस करुण किसकी। ओम जय हरे। तुम पूर्ण परमात्मा तुम अंतर्यामी स्वामी तुम अंतर्यामी पार ब्रह्म परमेश्वर पार ब्रह्म परमेश्वर तुम सबके स्वामी। ओम जय जगदीश हरे। तुम करुणा के सागर तुम पालन करता स्वामी तुम रक्षण करता मैं मूरख खल कामी मैं सेवक तुम स्वामी कृपा करो भरता। ओम जय जगदीश हरे। तुम हो एक अगोचर सबके प्राणपति स्वामी सबके प्राणपति किस विधि मिलो दया में किस विधि मिलो कृपा में तुमको मैं तुमके। ओम जय हरे। दीन बंधु दुख हरता तुम ठाकुर मेरे स्वामी। भार मिटाओ, ताप हरो देवा, स्वामी कष्ट हरो देवा। श्रद्धा भक्ति बढ़ाओ, श्रद्धा प्रेम बढ़ाओ, संतन की सेवा। ओम जय जगदीश हरे। तनु मन धन सब कुछ है तेरा, स्वामी सब कुछ है तेरा। तेरा तुझको अर्पण, प्रभु जी को प्रभु को समर्पण, क्या लागे मेरा। ओम जय जगदीश हरे। श्री श्याम सुंदर जी की आरती जो कोई नर गावे, स्वामी प्रेम सहित गावे। कहत शिवानंद स्वामी मन भजत हरे, हर स्वामी मन वांछित फल पावे। ओम जय जगदीश हरे, ओम जय जगदीश हरे, स्वामी जय दीनानाथ हरे। भक्त जनों के संकट, दास जनों के संकट क्षण में दूर करे। ओम जय जगदीश हरे। कर्पूर गौरम करुणावतारम, संसार सारम भुजगेन्द्रहारम, सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। त्वमेव माता त्वमेव बन्धो च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। नीलाम्बुजश्यामलकोमलाङ्गं सीतासमारोहृत्वानुभागं, हरो महासायक चारुचापं, नमामि रामं रघुवंशनाथ। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धो च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देवः। बोले भोग भगवान की। जलेन शीतलीकरणं पुष्पै देवाभिवन्दनम् आरोग्यात्माभिनन्दनम् आराध्यग्रहणं पुष्पाञ्जलिं समर्पयामि। नानासुगन्धपुष्पाणि यथाकालो भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वरः। बोले भागवत भगवान की जय। आरती ले लो बेटा, सबको आरती दिखा दो। सब लोगों को आरती दिखा दीजिए। मेरी यहाँ पे डिब्बा गिर गया। प्रहलाद भैया आप हमारे पास आ जाइए। प्रहलाद जी, आपका क्या नाम है? भुलवा आपका नाम? उद्धव जी, उद्धव जी भुला गए, आ जाइए। गुस्सा से आप बुआ सबको आरती दिखा दो। उद्धव जी उस गुस्सा वो सुरुआ उठाइए और वहाँ से ऐसे अग्नि कुंड में डालिए और हमको ला के दे दीजिए। ये सुरुआ उठाइए। हाँ हाँ हाँ, भस्म लाइए। हाँ बस बस। त्रायुखं जमदग्नेः कश्यपस्तत्रायुखं मा यद्देवे गोत्रायुखं तन्नो अस्तत्रायुखं यद्देवग्रीवाय त्रायुखम् अस्तु। आ जाइए सब लोग लगा लीजिए, छुट्टी आपकी। आ जाइए सब लोग, ये इधर आइए, आप भी आ जाइए। ये कह रहे थे माता जी, इधर आ जाइए। किसी को पुत्र वगैरह का संतान वगैरह की तो आवश्यकता नहीं है घर में किसी को। आप यजमान है, प्रसाद है, खीर है, मैं जानती नहीं हूँ। पूछ लीजिएगा तो। दीक्षा यहाँ हो तुम? अच्छा संतान नहीं है। हाँ? सच में लगाइए। आप लोग जैसे वो बीमार उमार हैं। नहीं, चलिए, जो लगाते जाइए, साइड होते जाइए। एक बार पूछ लीजिएगा सब कुछ। नहीं, वो तो है नहीं तो चाहिए। ऐसे नहीं दिया जाएगा ना, गुरु जी से अभिमंत्रित करके दिला जाएगा ना। चंदन लगाइए। गुरु जी से वो खीर खिला के मैं दूध देंगे। अच्छा ठीक।